ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। इदानीं वयम् इदानीम् एकः नवीनः विषयः मया ह्यः उक्तं। कारिका 88तः 90 पर्यन्तं वाक्ये वर्णपदप्रतीति इति विषयः। वाक्ये वर्णपदप्रतीति इति विषयः। कारिका क्षम्यतां तद् वस्तुतः वर्णपदप्रतीति अभवत्। वर्णपदवाक्येषु क्रमस्य कारणं किम् इति विषयः। वाक्ये पदं तस्य कारणं, पदे वर्णानां कारणम् इत्यादि विषये चर्चा अस्ति 88 तः 92 पर्यन्तं। तत्र इदानीं वयम् आरम्भं कुर्मः। तत्र प्रथमा कारिका अस्ति। वयं पठामः, पठित्वा अग्रे गच्छामः। प्रत्येकं व्यञ्जका भिन्ना प्रत्येकं व्यञ्जका भिन्ना वर्णवाक्यपदेषु यः वर्णवाक्यपदेषु तेषामत्यन्तभेदेऽपि संकीर्णा इव शक्तयः। शक्तयः। पुनरेकवारं। प्रत्येकं व्यञ्जका भिन्ना वर्णवाक्यपदेषु ये तेषामत्यन्तभेदेऽपि संकीर्णा इव शक्तयः। पदच्छेदं पश्यामः। प्रत्येकं व्यञ्जकाः भिन्नाः वर्णवाक्यपदेषु ये वर्णवाक्यपदेषु ये तेषाम् अत्यन्तभेदेऽपि संकीर्णाः इव शक्तयः इति पदच्छेदः। प्रत्येकं व्यञ्जकाः भिन्नाः वर्णवाक्यपदेषु ये तेषाम् अत्यन्तभेदेऽपि संकीर्णा इव शक्तयः। वर्णं पदं वाक्यं। वर्णं वर्णः पदं वाक्यम् एतान् व्यञ्जकध्वनिना एते अभिव्यक्ताः भवन्ति। तर्हि वर्णं पदं वाक्यम् एतस्य कृते यः व्यञ्जकध्वनिः अस्ति ते परस्परं भिन्नाः भवन्ति। वर्णात् भिन्नमस्ति पदं, पदात् भिन्नमस्ति वाक्यम्। एते सर्वे वस्तुतः व्यञ्जकध्वनयः, परन्तु एते परस्परं भिन्नाः। यदि ते भिन्नाः सन्ति चेदपि ते व्यङ्ग्यान् प्रकाशयति अथवा व्यङ्ग्यं प्रकाशयति। व्यङ्ग्यं नाम स्फोटः अथवा शब्दः अथवा अर्थः यत्किमपि तत्र भवन्तः वाक्यं। व्यङ्ग्यं नाम तस्य व्यञ्जकमस्ति ध्वनिः। व्यङ्ग्यस्य प्रकाशकाः इति दृष्ट्या एतेषां परस्परसम्बन्धः अस्ति। केषां? वर्णपदवाक्यानां। वस्तुतः वर्णपदवाक्यानां व्यञ्जकध्वनीनां परस्परं भेदः अस्ति, भिन्नमस्ति। तथापि
व्यङ्ग्यप्रकाशकत्वे व्यङ्ग्यस्य प्रकाशकत्वे ते परस्परं सम्बन्धिनः भवन्ति इति कथयितुम् एतस्याः कारिकायाः आरम्भः। वर्णपदवाक्येषु ये भिन्नाः व्यञ्जकध्वनयः सन्ति इति तदनन्तरं योजयतु। वर्णपदवाक्येषु ये भिन्नाः के तदेव अहं तत्र योजयितुम् उक्तवान्। ये भिन्नाः व्यञ्जकध्वनयः सन्ति व्यञ्जकध्वनयः सन्ति इति अस्माभिः योजनीयम्। तर्हि तत्र ये व्यञ्जकध्वनयः सन्ति तेषाम् इत्यपि तत्र नास्ति, तदपि अस्माभिः योजनीयम्। तेषां परस्परम् अत्यन्तभेदे अपि तेषां शक्तयः संकीर्णाः इव दृश्यन्ते इति अस्माभिः योजनीयम्। तर्हि तस्य अन्वयः भवति, सरलः अन्वयः। वर्णवाक्यपदेषु ये भिन्नाः व्यञ्जकध्वनयः भवन्ति, अर्थात् वर्णः पदं वाक्यम् इति अनेकरूपेषु ये अनेकरूपाः भवन्ति तेषाम् एकरूपता नास्ति। वर्णः भिन्नः, पदं भिन्नं, वाक्यं भिन्नं। तर्हि तादृशे पदेषु ये भिन्नाः व्यञ्जकध्वनयः सन्ति तेषां व्यञ्जकध्वनीनां किं भवति? तेषां व्यञ्जकध्वनीनां तत्र किमस्ति? तेषां व्यञ्जकध्वनीनां तेषां परस्परम् अत्यन्तभेदे अपि तेषां परस्परम्, अर्थात् वर्णस्य पदेन सह पदस्य वाक्येन सह परस्परम् अत्यन्तभेदे अपि अर्थात् महान् भेदः अस्ति एतयोः मध्ये, अत्यन्तभेदः अस्ति। अत्यन्तभेदे अपि किं भवति? तत्र तेषां शक्तयः, तेषाम् इत्युक्ते वर्ण वाक्य पदानां तेषां शक्तयः व्यञ्जकम् इति दृष्ट्या तेषां सामर्थ्यम् इति आशयः। तेषां शक्तयः इत्युक्ते ते सर्वे व्यञ्जकाः। कस्य व्यञ्जकाः? व्यङ्ग्यस्य व्यञ्जकाः। व्यङ्ग्यं नाम स्फोटः अथवा अर्थः, शब्दः। तस्य व्यङ्ग्यस्य व्यञ्जकाः सन्ति एते सर्वे वर्ण पद वाक्यानि। तर्हि तेषां शक्तयः व्यञ्जकम् इति दृष्ट्या एते सर्वे व्यञ्जकाः। तर्हि व्यञ्जकम् इति दृष्ट्या तेषां सामर्थ्यं संकीर्णाः इव दृश्यन्ते। संकीर्णाः इत्युक्ते अन्योन्यं सम्बन्धिताः इव दृश्यन्ते। संकीर्णाः इत्युक्ते एतस्य आशयः एवमस्ति, परस्परं भिन्नाः, तेषाम् अत्यन्तभेदः अस्ति, तथापि व्यञ्जकम् इति दृष्ट्या एते सर्वे व्यञ्जकाः। तर्हि व्यञ्जकम् इति दृष्ट्या किमस्ति? व्यञ्जकम् इति दृष्ट्या एते संकीर्णाः इव दृश्यन्ते इत्युक्ते परस्परं सम्बन्धिताः इव दृश्यन्ते। तथा अस्ति।
तत् केवलं तथा तथा दृश्यन्ते, वस्तुतः परस्परभेदः नास्ति, तथापि दृश्यन्ते। तद् कथम् इति किञ्चित् एतस्य स्वल्पं विवरणं करिष्यामि। ध्वनयः शब्दावगमनस्य उपायाः सन्ति। ध्वनयः शब्दावगमस्य अवबोधस्य वयं पूर्वम् आदितः एव अस्माकं सिद्धान्तः सः। ध्वनीनां कार्यं किमस्ति? ध्वनयः शब्दस्य अवबोधस्य उपायः अस्ति। एते परस्परं भिन्नाः सन्ति। तर्हि परस्परं भिन्नाः एते कथं वर्णसङ्घातरूपं पदं, पदसङ्घातरूपं वाक्यं च प्रकाशयन्ति इति प्रश्नः। कः प्रश्नः? एते परस्परं भिन्नाः ध्वनयः, यदि भिन्नाः सन्ति ध्वनयः, तर्हि वर्णसङ्घातरूपं पदमस्ति, पदसङ्घातरूपं वाक्यमस्ति। एवमस्ति खलु? वर्णानां सङ्घातः समूहः, सङ्घातो नाम समूहः, वर्णानां सङ्घातः पदं, पदसङ्घातरूपं वाक्यं, कारण पदानां समूहः अस्ति वाक्ये। तर्हि तत् एते ध्वनयः कथं प्रकाशयन्ति इति तत्र विषयः। तर्हि तस्य उत्तरं वर्णः पदं वाक्यम्, एते ध्वनयः व्यञ्जनकाले ते परस्परं भिन्नाः एव। यत्र अभिव्यञ्जनं भवति तस्मिन् काले अपि एते परस्परं भिन्नाः एव। यदा उदाहरणं गकारः, गकारे गकारस्य व्यञ्जकध्वनिः भवति, गकारस्य ग इति वर्णः, तस्य कश्चन ग इति मया उच्चारितः, तर्हि ग इति एक व्यञ्जकध्वनि भवद्भिः श्रुतः। सः गः गौः इति पदे नास्ति। ग इति भिन्नं भवति, गौ इति भिन्नं भवति। ग इति उच्चारितवर्णः गौ इत्यत्र नास्ति, एतत् परस्परं भिन्नमस्ति। ग इति एकवारं मया उच्चारितं, सः भिन्नः। गौः इति उच्चारितः तत्रत्य यः गकारः अस्ति सः भिन्नः। एवमेव गौः गच्छति, गौः गच्छति इत्यत्र गौः इति पदध्वनि, स पदध्वनि तत् नास्ति। गौः गच्छति इति गौः इति पदध्वनि गच्छति इत्यत्र नास्ति, तदपि सत्यं नास्ति। तर्हि तत्र गच्छति गौः गच्छति इति वाक्ये गौः इति पदम् अस्ति इति कल्पयति, तद् वस्तुतः सदा तथा नास्ति। गौः गच्छति इत्यत्र गौः गच्छति इति वाक्ये गौः इति पदं नास्ति, तत् केवलं ध्वनिः अस्ति, तत् केवलम् अर्थावबोधाय ध्वनिः अस्ति। तर्हि एवं गौः गच्छति इत्यत्र गौः इति पदमपि नास्ति, गौः इत्यत्र गकारः इति वर्णः अपि नास्ति, परन्तु एते सर्वे सन्ति इति भासते, केवलं भासः अस्ति एषः। एते सर्वे सन्ति इति भासते, तद् वस्तुतः सादृश्येन भासते, सादृश्येन भासते। तत् केवलं संकीर्णता अस्ति, सा केवलम् एका संकीर्णता अस्ति। केवलं सादृश्येन परस्परं सम्बन्धः अस्ति। ग इति अनन्तरं गौ इति तत्र कश्चित् सादृश्यमिव दृश्यते। गकारे गकारः, तदनन्तरं गौः इत्यत्र गौ इत्यत्र गकारः दृश्यते, सादृश्यमिव दृश्यते, परन्तु तथा नास्ति। इत्युक्ते ग इति वर्णस्य ध्वनेः गौः इत्यत्र ध्वनिना सह वा, गौः गच्छति इति वाक्यस्य ध्वनेः गौः इति पदस्य ध्वनिना सह केवलं सादृश्यम् अस्ति, केवलं
सादृश्यमस्ति। तादृशी सादृश्य संकीर्णता वस्तुतः सा संकीर्णता अस्ति खलु, संबंधः अस्ति खलु। सः सा संकीर्णता पदे वर्णः वाक्ये पदम् इति भासस्य कारणमस्ति। सा या संकीर्णता अस्ति, सा या सादृश्य संकीर्णता अस्ति, सा या सादृश्य संबंधता अस्ति, सा वस्तुतः पदे वर्णाः वाक्ये पदानि सन्ति इति भासस्य कारणं भवति। तत् केवलं भासः। वस्तुतः शाब्दबोधः नाम अखण्ड वाक्यस्फोटः भवति। एकैकपदस्य तथा नास्ति। तदेव वयं पूर्वम् उक्तवन्तः, गतवर्गे तदुक्तवन्तः वयम्। एकैकवर्गस्य एकैकवर्णस्य वा एकैकपदस्य नास्ति। अन्तिम उच्चारित ध्वनिना सह पूर्वोच्चारित ध्वनीनां सहायेन किं भवति, अखण्ड वाक्यस्फोटः भवति। ह्यः अपि वयम् उक्तवन्तः, नवनवतितम अनन्तरम् एकं योजयति चेत् शतं भवति। परन्तु नवनवतितः एकयोजन संदर्भे पूर्वोक्त एकं द्वे त्रीणि चत्वारि इति सर्वेषां सहकारः तत्र अस्ति। तेषां सर्वेषां सहकारेण, तासां सर्वासां संख्यानां सहकारेण नवनवतितः शतं गच्छति। एवमेव अत्रापि, परन्तु परस्पर संबंधः अस्ति इव भासते। तस्य भासस्य कारणं सादृश्य संकीर्णता अस्ति। तत् केवलं सादृश्यम् अस्ति, तद् वस्तुतः सत्यं नास्ति। तत् केवलं किमस्ति, भासः अस्ति। तस्य भासस्य कारणं किमस्ति, ताः शक्तयः, तत्र पूर्वमुक्तं तेषां शक्तयः संकीर्णाः इव दृश्यन्ते, परस्परं संबन्धिताः इव दृश्यन्ते इति तस्य कारिकायाः विवरणम् अस्ति। इति सामान्यतः एतस्य विवरणं। तर्हि पश्यामः वयं तत्र कथमस्ति, तत्र एकवारं पुनः अन्वयक्रमं पश्यामः। वर्ण पद वाक्येषु अथवा वर्ण वाक्यपदेषु ये भिन्नाः व्यञ्जकध्वनयः सन्ति, वर्णः पदं वाक्यम् इति व्यञ्जकध्वनयः सन्ति, तद् ब्राकेट् मध्ये तेषां व्यञ्जकध्वनीनां, तेषाम् इति ब्राकेट्, तेषां परस्परम् अत्यन्तभेदे अपि, तेषां परस्परम् अत्यन्तभेदे अपि किं भवति, तेषां परस्परम् अत्यन्तभेदे अपि तेषाम् इत्युक्ते व्यञ्जकध्वनीनां शक्तयः नाम सामर्थ्यं। कीदृशं सामर्थ्यं, व्यञ्जकम् इति दृष्ट्या सामर्थ्यं, कारणं ते सर्वे ध्वनयः व्यञ्जकाः। तर्हि व्यञ्जकम् इति रीत्या अथवा इति दृष्ट्या अथवा इति स्थित्या तस्य सामर्थ्यं किं भवति, संकीर्णा इव दृश्यन्ते, परस्परं संबन्धिताः इव दृश्यन्ते। परस्परभेदः अस्ति, परस्परं संबन्धः नास्ति, तथापि परस्परं संबन्धिताः इव दृश्यन्ते इति तत्रत्य सिद्धान्तः। तावदेव तस्मिन् विषये वक्तव्यमस्ति। सा कारिका एतावदेव विवरणात्मकमस्ति। वर्णपदवाक्येषु ये भिन्नाः व्यञ्जकध्वनयः भवन्ति सन्ति, तेषां परस्परम् अत्यन्तभेदे अपि तेषां शक्तयः संकीर्णाः इव दृश्यन्ते इति कारिकायाः अन्वयः, सामान्यविवरणमपि मया प्रदत्तम्। यदि भवतां संशयः नास्ति तर्हि वयम् अग्रे गन्तुं शक्नुमः। ओ क्षम्यताम्। तद्
स्टेज तत्र स्क्रीन् शेरिङ्ग् इति आसीत् तद् कुत्रापि गतम्। एकनिमेषः। हाँ, अग्रिम तर्हि एतां कारिकां वयं पठित्वा अग्रे गच्छामः। अहं पश्यामि महोदय तस्मिन् विषये कोऽपि संशयः न स्यात्। प्रत्येकं व्यञ्जका भिन्ना प्रत्येकं भिन्ना वर्णवाक्यपदेषु ये वर्णवाक्यपदेषु ये तेषामत्यन्तभेदेऽपि तेषामत्यन्तभेदेऽपि सङ्कीर्णा इव शक्तयः सङ्कीर्णा इव शक्तयः। अग्रिमा कारिका। नव अशीतितमा कारिका। यथैव दर्शनैः पूर्वैर् यथैव दर्शनैः पूर्वैः दूरात् सन्तमसेऽपि वा दूरात् सन्तमसेऽपि वा अन्यथा कृत्य विषयम् अन्यथा कृत्य विषयम् अन्यथैवाध्यवस्यति अन्यथैव अध्यवस्यति। यथैव दर्शनैः पूर्वैः यथैव दर्शनैः पूर्वैः दूरात् सन्तमसेऽपि वा दूरात् सन्तमसेऽपि वा अन्यथा कृत्य विषयम् अन्यथा कृत्य विषयम् अन्यथैवाध्यवस्यति। अन्यथैवाध्यवस्यति। एवं तत्र एवमस्ति विषयः। इदानीं वयम् उक्तवन्तः वर्ण पद वाक्येषु वर्णावयवाः वा वर्णाः वा पदानि वा वास्तवरूपेण न सन्ति इति अस्माभिः इदानीं प्रतिपादितम्। इदानीं पर्यन्तं तदेव उक्तम् अस्माभिः। किम् उक्तं? वर्ण पद वाक्येषु वर्णावयवाः अथवा वर्णाः अथवा पदानि वा वास्तवरूपेण सत्यरूपेण न सन्ति इति इदानीं पर्यन्तं कथितम्। तर्हि अवयवाः न सन्ति तेषां, परन्तु तत्र अवयवाः सन्ति इति दृश्यते। अवयवाः तु न सन्ति, वर्णे वर्णावयवाः न, पदे वर्णाः अपि न, वाक्ये पदानि अपि न इति तु सत्यम् अस्माभिः उक्तं, परन्तु सन्ति इव दृश्यते। तस्य कारणम् इदानीं विव्रियते। तस्य कारणं विव्रियते अनया कारिकया। यथैव दर्शनैः पूर्वैः दूरात् संतमसे अपि वा अन्यथा कृत्य विषयम् अन्यथैव अध्यवस्यति। यथैव दर्शनैः पूर्वैः दूरात् संतमसेऽपि वा अन्यथा कृत्य विषयम् अन्यथैव अध्यवस्यति इति तत्र कारिकायाः पदच्छेदः। तत्र एवमस्ति, यथैव येन प्रकारेण, यथैव इत्युक्ते येन प्रकारेण चक्षुषा दूरात् दूरात् तत्र यदा वयं दूरात् अन्धकारे कश्चन वृक्षः तिष्ठति।
किञ्चित् दूरे वयं स्मः, किञ्चित् वनप्रदेशः, तादृशं स्थानं। तत्र कश्चन वृक्षः दूरे दृश्यते, परन्तु अन्धकारे स्पष्टं दृश्यते। किञ्चित् तादृश आकारः अस्ति, तद् दृष्ट्वा कदाचित् मनसि हस्ति इति दृश्यते। कश्चन गजः तिष्ठति इव विचारः भवति। कारणम् अन्धकारः सम्यक् न दृश्यते। तर्हि दूरतः एवं दृष्ट्वा आकारमात्र उपलब्धौ, तस्य केवलम् आकारः दृश्यते। तर्हि तद् दृष्ट्वा, वृक्षादीन् दृष्ट्वा हस्ति इति तत्र किं भवति? तदेव उक्तं, दूरात् स्थित्वा, यथैव दूरात् स्थित्वा अथवा सन्तमसे, सन्तमसे एकं तु दूरतः, अन्यथा अन्धकारे, अन्धकारे यः वस्तुविशेषः अस्ति तं दृष्ट्वा पूर्वैः दर्शनैः विषयम् अन्यथा कृत्य ज्ञातं भवति। यदा वयं वदामः सर्परज्जु ज्ञानम्, अन्धकारे कुत्रचित् कश्चन रज्जुः पतितः, तद् दृष्ट्वा अस्माकं मनसि रज्जुं दृष्ट्वा सर्पः इव बोधः जायते। एवमेवं दूरतः अन्धकारे वृक्षं दृष्ट्वा गजः इति बोधः जायते। एतत् सामान्यम् उदाहरणमस्ति। यथैव दूरात्, तद् दूरम् एकं कारणं भवितुमर्हति। दूरात् स्थित्वा अथवा सन्तमसे वा, सन्तमसे वा इत्युक्ते अन्धकारे वा स्थितं वस्तु, तत्र किमपि वस्तु स्थितं, वृक्षो वा रज्जुर्वा स्थितं वस्तु पूर्वैः दर्शनैः, पूर्वैः दर्शनैः इत्युक्ते प्रथमावलोकनेन, प्रप्रथमावलोकनेन, यदा वयं प्रथमं यदा पश्यामः प्राथमिकदर्शनैः, प्राथमिकदर्शनैः विषयम् अन्यथा कृत्य ज्ञातं भवति, अन्यथा कृत्य ज्ञातं भवति। अन्यथा कृत्य इत्युक्ते वृक्षः गजमिव, रज्जुः सर्प इव अन्यथा कृत्य, स्वरूपेण अन्यथा कृत्य, हस्तित्वेन सर्पत्वेन च गृहीत्वा तत्र अस्माकं मनसि पुनः स एव विचारः भवति, एषः गजः अस्ति, एषः सर्पः अस्ति इति विचारः भवति। तर्हि एवम् अन्यथा कृत्य ज्ञानं तस्मिन् पुनर्दर्शनेन, तद् ब्राकेट् मध्ये स्थापनीयम् अस्माभिः। तर्हि तत्र प्रथमतः वदामि, यथैव दूरात्, तदनन्तरं स्थित्वा इति ब्राकेट्, दूरात् स्थित्वा पुनः अथवा सन्तमसे वा इति, अथवा, अथवा इति तत्र नास्ति, तदस्माभिः योजनीयम्। अथवा सन्तमसे वा स्थितं वस्तु, स्थितं वस्तु इति तत्र नास्ति, स्थितं वस्तु इति अस्माभिः योजनीयम्। सन्तमसे वा स्थितं वस्तु, तर्हि तावत्पर्यन्तं यथैव दूरात् स्थित्वा अथवा सन्तमसे वा स्थितं वस्तु पूर्वैः दर्शनैः, प्राथमिकदर्शनैः इति अर्थः। पूर्वैः दर्शनैः इत्युक्ते प्राथमिकैः दर्शनैः किं भवति? विषयम् अन्यथा कृत्य ज्ञातं, विषयम् अन्यथा कृत्य ज्ञातं। विषयं नाम तत्र वृक्षस्य स्थाने गज इति, रज्जोः स्थाने सर्प इति अन्यथा कृत्य ज्ञातं भवति। पुनः तस्मिन्नेव वस्तुविशेषे किञ्चित् पुनः दर्शनेन, अर्थात् ध्यानपूर्वकदर्शनेन पुनः किं भवति? अन्यथैव अध्यवस्यति। यदा वयं किञ्चित् प्रकाशम् आनीय तत्र पश्यामः अथवा किञ्चित् समीपं गत्वा पश्यामः, तदा अस्माभिः अन्यथैव दृश्यते। तत्र किं भवति? स एव वस्तुविशेषः पुनः वृक्षः इव दृश्यते,
रज्जुः इव उच्यते, अन्यथैव अध्यवस्यति इति एकं दृष्टान्तं तत्र आचार्यः प्रतिपादयति। वर्णपदवाक्येषु अवयवाः न सन्ति चेत् तेन प्रकारेण द्रष्टुं किं कारणम् इति प्रश्नः। तत्र तथा दृश्यते इति सत्यं नास्ति। तस्य कृते उदाहरणेन आचार्यः अत्र स्पष्टयति। अंधकारे कश्चन रज्जुविशेषः तं दृष्ट्वा दूरतः सर्पः इव भासते। अंधकारे स्थितं वृक्षं दृष्ट्वा कदाचित् प्राथमिकदर्शने गजः इति भासः भवेत्। एतेन प्रकारेण सर्परूपेण वा गजरूपेण वा यां वस्तुविशेषं वयं दृष्टवन्तः तं वस्तुविशेषं पुनः सावधानं पश्यामः चेत्, अर्थात् किञ्चित् अधिक अवधानेन वयं पश्यामः चेत् तत् सः सर्पः न रज्जुः इति, सः गजः न वृक्षः इति तत्र अवगन्तुं शक्यते, तत्र अतः अवगन्तुं शक्यते। एतेन प्रकारेण वर्णपदवाक्येषु येषाम् अवयवानां प्रतीतिः भवति ते अपि वस्तुतः अनवधानेन भवति। यदा वयम् अखण्डवाक्यस्फोटं वयम् अवगच्छामः तत्र पुनः न वर्णः न पदं न वाक्यं। यदा वयं सावधानेन समीपं गत्वा पश्यामः तर्हि वृक्षस्य अवबोधः भवति, तदा पुनः गजः नास्ति। समीपं गत्वा पश्यामः रज्जोः, तदा सर्पः नास्ति, रज्जुः इति बोधः भवति। पुनः वयं कियदपि कुर्मः तत्र पुनः सर्पबोधः न भवति, कियदपि कुर्मः पुनः तत्र गजबोधः न भवति। एवमेव यदि एकवारम् अखण्डवाक्यस्फोटः भवति पुनः तत्र वर्णस्य वा पदस्य वा वर्णावयवस्य वा वाक्यस्य वा किमपि तत्र रोल् नास्ति। तत् केवलं पूर्वमस्तीव भासते, केवलं पूर्वमस्तीव भासते। तदा एकवारं ज्ञातं भवति, एकवारम् अवगतं भवति, अखण्डवाक्यस्फोटस्य अवगमनं भवति, तदनन्तरं ते न भवन्ति, ते निर्गताः भवन्ति, तेषां कार्यं नास्ति। यदा भवन्तः रज्जुं दृष्ट्वा सर्पमिव मत्वा भवन्तः भयविह्वलादिकम् अनुभवन्ति। यदि भयविह्वलादिकम् अनुभवन्ति वस्तुतः किं दृष्ट्वा अनुभवन्ति? सर्पं दृष्ट्वा वा? न, भवन्तः किं दृष्टवन्तः? रज्जुं दृष्टवन्तः। परन्तु रज्जुं दृष्ट्वा सर्पबोधः भवति, सर्पबोधः भवति इति तत् सत्यम् इति, तत् सत्यमित्येव चिन्तयित्वा भय विह्वल स्वेद इत्यादि सर्वं भवति। परन्तु तदनन्तरम् एकवारं प्रकाशे पुनर्दर्शने रज्जुमिति ज्ञात्वा एकमेकवारम् अय्यो एतावत् पर्यन्तं मया किं चिन्तितम् इति उक्त्वा तद् विस्मरति। एवमेव वृक्षं दृष्ट्वा दूरतः गजबोधः भवति, समीपं गत्वा पश्यामः वृक्षमिति अवगम्य किं भवति? हसति आत्मानम् एकवारं, किं मया चिन्तितम् इति। एवमेव अखण्डवाक्यस्फोटविषये अपि वर्णपदवाक्यानि इति केवलं भासन्ते, पुनर्दर्शने तदा एकवारं वाक्यस्फोटस्य अखण्डवाक्यस्फोटस्य अवगमनं यदा भवति तदनन्तरं पुनः एते न तिष्ठन्ति, तावत्पर्यन्तं भासन्ते, तावत्पर्यन्तं तत् सत्यमित्येव। यदा इदानीं भवन्तः एकं रज्जुं दृष्टवन्तः, सर्पमिति बोधः जातः, तदनन्तरं यावत्पर्यन्तं भवते रज्जुबोधः न जातः तर्हि भवतां मनसि तद् सर्वदा सर्प इत्येव भवति। द्वितीयदिवसेपि भवन्तः वदन्ति तत्र ह्यः सायं मया तत्र एकः सर्पः दृष्टः, परन्तु तस्मिन्नेव क्षणे सः सर्पः नास्ति इति भवन्तः जानन्ति, पुनः अपरेस्मिन् दिने न वदति अहं ह्यः सर्पं दृष्टवान् इति।
तर्हि एषा अवस्था अस्ति वैयाकरणानाम् अन्येषाम्। वैयाकरणः यदा रज्जुं ज्ञात्वा एष रज्जुः अस्ति सर्पः नास्ति इति अवस्थां प्राप्नोति व्याकरण अध्ययनेन। अन्ये तथा न कुर्वन्ति। अन्ये सर्प इत्येव मत्वा अग्रे 15 स्थानेषु गत्वा वदन्ति ह्यः सायङ्काले मया सर्पः दृष्टः इति वैयाकरणानाम् अन्येषां भेदः। तर्हि व्याकरणशास्त्रं नाम व्याकरणशास्त्रस्य उद्देशः नाम एवं एतद् बोधयितुं व्याकरणशास्त्रं। वस्तुतः वर्ण पद वाक्य इत्यादिकं केवलं भासः। वस्तुतः सत्यं नाम अखण्ड वाक्यस्फोटः इति सत्यम् इति व्याकरणशास्त्रस्य उद्देशः। इति एतस्य दृष्टान्तेन आचार्यः अत्र प्रतिपादितः। यथैव दूरात् स्थित्वा अथवा सन्तमसे वा स्थितं वस्तु पूर्वैः दर्शनैः विषयम् अन्यथा कृत्य ज्ञातं तस्मिन् पुनर्दर्शनेन तत्र पुनः दर्शनेन इति अस्माभिः योजनीयं। तस्मिन् पुनः दर्शनेन अन्यथैव अध्यवस्यति इति। अर्थात पूर्वम् अव्यक्तालोचितं रज्जुवृक्षादि अन्याकारेण भासमानमपि व्यक्तालोचनदशायां स्व आकारेण रज्जुत्ववृक्षत्वादिना गृह्यते इति तत्र पुस्तके अस्ति। भवन्तः द्रष्टुं शक्नुवन्ति। तत्र एतदेव वाक्यम्। एतद् वाक्यं बहु महत्त्वपूर्णमस्ति। पूर्वम् अव्यक्तालोचितं रज्जुवृक्षादि अन्याकारेण भासमानमपि व्यक्तालोचनदशायां स्व आकारेण रज्जुवृक्षत्वादिना गृह्यते। एवं पूर्वपूर्व ध्वनिप्रकाशनवेलायां तिरोहितात्मस्वरूपः वाक्यस्फोटः वर्णपदाकारेण भासमानोऽपि अन्तिमध्वनिप्रकाशनवेलायां स्वरूपेण प्रकाशत इति भावः। एतत् स्पष्टं यः प्रतिपादितं तदेव पश्यतु। पूर्वपूर्व ध्वनिप्रकाशनवेलायां तिरोहित आत्मस्वरूपः वाक्यस्फोटः। तत्र वाक्यस्फोटः तिरोहितः भवति आरम्भे। रामः किं वाक्यस्फोटः स्पष्टः न। वनं स्पष्टः न। गच्छति ति उत्तरकाले किं भवति वर्णपदाकारेण भासमानः अपि अन्तिमध्वनिप्रकाशनवेलायां स्वरूपेण प्रकाशते इति भावः। एतदेव वस्तुतः मण्डनमिश्रैः उक्तम् इति तत्र अस्ति एकं वाक्यम्। आरूपालोचिते स्वस्ति आरूपालोचिते स्वस्ति ह्यन्यद्भाव प्रकाशनम् इति। आरूपालोचितेषु इत्युक्ते अव्यक्तालोचितेषु इत्यर्थः। तत्र प्रथमम् अव्यक्तं भवति, तदनन्तरं व्यक्तं भवति। प्रथमम् अव्यक्तं भवति, तदनन्तरं व्यक्तं भवति इत्याशयः। एतस्य कारिकायाः विवरणम् एतावत् पर्याप्तं। पठामः। यथैव दर्शनैः पूर्वैः दूरात् सन्तमसेऽपि वा अन्यथा कृत्य विषयम् अन्यथैवाध्यवस्यति। दृष्टान्तम् उपपाद्य दार्ष्टान्तिकम् उपपादयति। इदानीम् एकं दृष्टान्तम् आचार्येण अत्र उपस्थापितम्।
तर्हि तस्य दृष्टान्तस्य दार्ष्टान्तिकेन सह तत्र समन्वयः करणीयः। तर्हि तत् समन्वयार्थम् अग्रिमा कारिका व्यज्यमाने तथा वाक्ये व्यज्यमाने तथा वाक्ये वाक्याभिव्यक्तिहेतुभिः वाक्याभिव्यक्तिहेतुभिः भागावग्रहरूपेण भावग्रहरूपेण पूर्वं बुद्धि प्रवर्तते। पूर्वं बुद्धि प्रवर्तते। व्यज्यमाने तथा वाक्ये व्यज्यमाने तथा वाक्ये वाक्याभिव्यक्तिहेतुभिः वाक्याभिव्यक्तिहेतुभिः भागावग्रहरूपेण भागावग्रहरूपेण पूर्वं बुद्धि प्रवर्तते। पूर्वं बुद्धि प्रवर्तते। व्यज्यमाने तथा वाक्ये वाक्याभिव्यक्तिहेतुभिः भागावग्रहरूपेण भागौ अग्रहरूपेण इति भागावग्रहरूपेण पूर्वं बुद्धिः प्रवर्तते इति पदच्छेदः। व्यज्यमाने तथा वाक्ये वाक्याभिव्यक्तिहेतुभिः भागावग्रहरूपेण अवग्रहरूपेण पूर्वं बुद्धिः प्रवर्तते इति पदच्छेदः। तथा इति अस्माभिः आरम्भः करणीयः। तथा इति किमर्थं? पूर्वकारिकायाः आरम्भः यथा इति आसीत्, यथैव इति आसीत्, तद् दृष्टान्तमस्ति। यथा इदानीं तस्य दार्ष्टान्तिकं वदति इति कृत्वा तथा, यदा यथा तत्र उक्तं तथा अत्र इति आशयः। यथा तथा तथा तेन प्रकारेण यदा पूर्वोक्तप्रकारेण दूरात् सन्तमसे वा तत्र गजस्य वा सर्पस्य वा यः पूर्वधारणा जाता पूर्वभासः तदनन्तरं पुनर्दर्शनेन अन्यथैव अवधार्यते इति पूर्वोक्तं यथा तथा। वाक्य अभिव्यक्ति हेतुभिः इत्युक्ते हेतु ध्वनिः अस्ति। हेतुभिः इत्युक्ते ध्वनिभिः। कीदृशध्वनिभिः? अभिव्यक्तिहेतुभिः। अभिव्यक्तिहेतुभिः ध्वनिभिः। अभिव्यक्तिनिमित्तं हेतु अस्ति ध्वनि। कस्य अभिव्यक्तिनिमित्तं? वाक्य अभिव्यक्तिनिमित्तं। तदेव वाक्य अभिव्यक्तिहेतुभिः। अर्थात् वाक्यं यैः बोधयति तैः ध्वनिभिः। हेतु अत्र हेतुभिः नाम ध्वनिभिः। ध्वनिभिः इति अस्माभिः कंसे योजनीयं। वाक्यास्य अभिव्यक्तिनिमित्तं हेतु अस्ति ध्वनि। तर्हि वाक्याभिव्यक्तिहेतुभिः इत्युक्ते ध्वनिभिः इत्यर्थः। वाक्यस्य अभिव्यक्ति केन कारणेन भवति? तस्य हेतुः कः? ध्वनि। वाक्याभिव्यक्तेः हेतु नाम ध्वनि अस्ति। वाक्याभिव्यक्तेः हेतु ध्वनि अस्ति। वाक्यस्य अभिव्यञ्जकत्वम् अभिव्यक्तिः केन भवति? ध्वनिना भवति। तदेतावत्पर्यन्तं वयम् उक्तवन्तः। तर्हि वाक्याभिव्यक्तिहेतुभिः इत्युक्ते सरलरूपेण ध्वनिभिः इत्यर्थः। ध्वनिभिः इत्युक्ते तत्र विशेषणमस्ति, विशेषं ध्वनिभिः।
तर्हि वाक्याभिव्यक्तिहेतुभिः ध्वनिभिः इति। तथा वाक्याभिव्यक्तिहेतुभिः ध्वनिभिः किं भवति? ध्वनिभिः वाक्ये व्यज्यमाने सति सप्तमी अस्ति, तत्र सति सप्तमी अस्ति। वाक्ये व्यज्यमाने सति यदा वाक्यस्य व्यञ्जकत्वं भवति, वाक्ये व्यज्यमाने सति सति सप्तमी प्रयोगः, यदा वाक्यस्य व्यञ्जनं भवति, अभिव्यक्तिः भवति, तदा पूर्वं वाक्ये व्यज्यमाने सति पूर्वं किं भवति? भागावग्रहरूपेण यदा वयम् अन्धकारे वृक्षं दृष्ट्वा गजः इव पूर्वावग्रहः, रज्जुं दृष्ट्वा सर्प इव पूर्वावग्रहः। एवम् अत्रापि पूर्वं कीदृश अवग्रहः भवति? कीदृशभेदः कवबोधः भवति? भागावग्रहरूपेण इति। अर्थात् प्रथमं वर्णः, तदनन्तरं पदं, तदनन्तरं वाक्यम् इति भागावग्रहरूपेण बुद्धिः प्रवर्तते। यदा अस्माकं बुद्धिः कथं प्रवृत्ता? पूर्वं सन्तमसे वृक्षं दृष्ट्वा गजः इव, रज्जुं दृष्ट्वा सर्पः इव। अत्रापि ध्वनिभिः वाक्ये व्यज्यमाने सति, व्यज्यमानकाले, अभिव्यक्तिकाले, आरम्भे इत्यर्थः। तदनन्तरं पूर्ण अवबोधः भवति, तदा एतत् सर्वं नास्ति पुनः, न वर्णः, न पदं, न वाक्यं, किमपि न। यदा तत्र पुनर्दर्शनेन वयं दृष्टवन्तः, रज्जु समीपं दृष्ट्वा वयम् अवगतवन्तः एषः सर्पः नास्ति, रज्जुः अस्ति इति, तत्र विषयः सम्पन्नः। एवम् अत्रापि किं भवति? पूर्वं भावावग्रहरूपेण बुद्धिः प्रवर्तते, इत्यर्थः। अखण्डवाक्ये वर्णोऽपि न, पदमपि न, अस्ति इति केवलं भासः। कथं? रज्जुं दृष्ट्वा सर्प इव, रज्जुं दृष्ट्वा सर्प इव। वर्णपदवाक्यानां भासः वाक्ये किमर्थं जातः, केन जातः इत्यस्य अस्माभिः पूर्वं प्रतिपादितं। दूरतः वृक्षं दृष्ट्वा गज इव अभवासः जातः तद्वत्। वस्तुतः तत्र सर्पः अपि न, गजः अपि न, तत्र रज्जुः अस्ति, वृक्षः अस्ति इति सत्यं तथ्यं यदा वयं पुनर्दर्शने ज्ञातवन्तः। पुनर्दर्शने इत्युक्ते किञ्चित् बोधपूर्वतया वयं यदा दृष्टवन्तः तदा ज्ञातं। तद्वत् शास्त्रज्ञानेन सह अवधानतया वयं पश्यामः, तर्हि वाक्येषु पदमपि न, वर्णः इति न इति अवगन्तुं शक्यते। शास्त्रबुद्ध्या पश्यामः। तत्र कीदृशं? तदर्थं शास्त्रज्ञानम् आवश्यकम्। शास्त्रज्ञानेन विना एतद् अवगन्तुं न शक्नोति। शास्त्रज्ञानेन विना सामान्यजनाः एतद् अवगन्तुं न शक्नुवन्ति। ते तत्र वर्णः, पदं, वाक्यं, तदेव वस्तुतः वाक्यपदीयं ब्रह्मकाण्ड इत्यस्य आशयः एव शब्दशास्त्रस्य तत्त्वज्ञानमस्ति। फिलोसफी ऑफ द साउंड, शब्दस्य तत्त्वज्ञानम् इति अस्माकम् अध्ययन विषयः। शब्दस्य तत्त्वज्ञानम् एवमस्ति। तद् यावत्पर्यन्तं तत्त्वं न जानाति तावत्पर्यन्तम् एतत् सर्वं सत्यम्। अहं पूर्वम् उक्तवान्, यदा अन्धकारे रज्जुं दृष्ट्वा सर्प इव बोधः भवति, स प्रकाशं नीत्वा तत् करेक्ट् यावत्पर्यन्तं सः रज्जुः इति न जानाति तावत्पर्यन्तं तस्य दृष्ट्या सः सर्पः एव। 5 दिनानि सः तस्मिन्नेव स्थाने तत् पश्यति चेदपि किं वदति? तत्र सर्पः अस्ति इत्येव वदति। यावत्पर्यन्तं
शास्त्रज्ञानं न भवति तावत्पर्यन्तं वर्णपदवाक्यानि सत्यानि। यदा एकवारं शास्त्रज्ञानं भवति तदनन्तरं तन्न भवति, तदनन्तरं तत् वस्तुस्थितिं वयम् अवगन्तुं शक्नुमः इति एतस्य वस्तुतः एतस्य आशयः। तदेव तत्र उक्तं, तथा वाक्याभिव्यक्तिहेतुभिः ध्वनिभिः वाक्ये व्यज्यमाने पूर्वं भागावग्रहरूपेण बुद्धिः प्रवर्तते इति उक्तम् इति तस्य अन्वयः। स्पष्टः अस्ति अर्थः? इदानीं विषयः स्पष्टः जातः? अस्तु। तथा वाक्याभिव्यक्तिहेतुभिः ध्वनिभिः वाक्ये व्यज्यमाने पूर्वं भागावग्रहरूपेण बुद्धिः प्रवर्तते इति तत्र 90तमा कारिका। तत्र इदानीं कारिकाद्वयम् अवशिष्टमस्ति अस्मिन् विषये। तत्र यथानुपूर्वी नियमो विकारक्षीरबीजयोः तथैव प्रतिपत्तॄणां नियतो बुद्धिषु क्रमः इति कारिका। भागवत्स्वपि तेष्वेव रूपभेदो ध्वने क्रमात् निर्भागेष्वभ्युपायो वा भागभेद प्रकल्पनम् इति कारिकाद्वयम्। तत्र अग्रिमा कारिका तस्य विषये किञ्चित् उक्त्वा अद्य समापयामः। पश्यतु, दूरदेशे कमपि वृक्षं दृष्ट्वा केवलं गजः इत्येव बोधः जायते इति नास्ति। एवं निश्चितरूपेण गजः एव ज्ञायते, गजबोधः एव भवति इति नास्ति। दूरे वृक्षं दृष्ट्वा पर्वतः वा, लघुगिरिः वा, मेघः वा इत्यादि भिन्न भिन्न विचाराः भवितुमर्हन्ति। तत्र एकं नियतस्वरूपत्वं नास्ति तस्य। तत्र भवतां मनसि वृक्षं दृष्ट्वा गजः इत्येव भासेत इति नियमः नास्ति। कदाचित् पर्वतः इत्यपि चिन्ता भवति, कदाचित् मेघः इति चिन्ता भवति, बोधः भवति। तत्र कोऽपि नियमयितुं न शक्नोति। भवता एवमेव चिन्तनीयमिति, एवमेव भवतां मनसि भासनीयम् इति नियमः न भवति। परन्तु इत्युक्ते तत्र कोऽपि निश्चितक्रमः नास्ति इत्यर्थः अवबोधे। परन्तु प्रकृते तथा नास्ति। प्रकृते वर्णं, पदं, वाक्यम् इति कश्चन नियतः क्रमः अस्ति। भवन्तः अवभासः भवति इति उक्तं, परन्तु अवभासे रज्जुं दृष्ट्वा सर्पः एव इति अवभासः भवति इति नियमः नास्ति। वृक्षं दृष्ट्वा गजः इत्येव अवभासः भवेत् इत्यपि नास्ति। तद् दृष्ट्वा भिन्न भिन्न बोधः भवितुमर्हति। पर्वत इव, मेघः इव इति भिन्नः भवितुमर्हति। अर्थात् तत्र एकः निश्चितक्रमः नास्ति। प्रकृते तु तथा नास्ति। प्रकृते निश्चितक्रमः अस्ति। अत्र वर्णः, पदं, वाक्यम् इति कश्चन नियतः क्रमः अस्ति। तस्य कारणं किम् इति प्रश्नः। तस्य कारणं किम्? तस्य कृते आचार्यः अन्येन केनचित् दृष्टान्तेन प्रतिपादयितुम् 91तमा कारिका प्रवृत्ता। तस्मिन् विषये वयं श्वः पश्यामः। कः लौकिकदृष्टान्तः तत्र एतस्य क्रमस्य कारणरूपेण आचार्यः उपस्थापितः इति वयं श्वः तत्र अस्माकं वर्गे वयं पश्यामः। इदानीम् एतां कारिकां पठित्वा अद्यतनवर्गम् अत्र समापयामः। व्यज्यमाने तथा वाक्ये वाक्याभिव्यक्तिहेतुभिः
वाक्याभिव्यक्तिहेतुभिः भागावग्रहरूपेण भागावग्रहरूपेण पूर्वं बुद्धि प्रवर्तते। पूर्वं बुद्धि प्रवर्तते।